ते तवमानस्तनो खुबिभ्रतः प्रजावन्तः सचेमहि एखते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभाग आखुस्ते पशोः अवरुद्रमदि मय्यजवदेवन्त्र्यम्बकं मज्जधानो वस्य संस्कारद्यधानः श्रेयसंस्कारद्यधानो व्यवसाययात भेखजमसि भेखजङ्घवेश्वाय पुरुखाय भेखजं सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनाद्दितो मुक्षीयमामुतः एतते रुद्रा वसन्तेन परमो जवतोत्तिः अवतत धन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखम् जद्देवे कुत्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामासि स्वाधितिस्ते पिता नमस्ते अस्तु मामाहेगं तेः निवर्तयाम्यायुखे नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्जाय हरिः ॐ।